श्रीमत्सद्गुरु पद्मनाभाचार्य स्वामी महाराज की जय। श्रीमत्सद्गुरु ब्रह्मेशानंदाचार्य स्वामी महाराज की जय। श्रीमत्सद्गुरु महाराज की जय। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धरतासि त्वमेव केवलं धरतासि त्वमेव केवलं धरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं धृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचारम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवादरात्तात् सर्वतो मां पाहि पाहि त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूरिरापो नलो निलो नभः त्वं चत्वारि वाक्पदायि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुद्राय वर्णादितदनन्तरम् अनसवारः परतरः अर्धेन्दुलसितं आरेण रुद्धम् एतत्तवमनुस्वरूपम् यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनसवारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नारसन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकर्षिः निचृतायतरी छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तम् आशमङ्कुशधारिणम् ररं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं
अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो गणाधिपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमोदतये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुगानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीता त्वं देवत्रयातीता त्वं त्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चाय वर्णादिन्दरनन्दन अनुसवारः परतरः अर्धेन्दुरतिक्रमं तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् विष्णुरूपम् ज्ञानसन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निजरतगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदञ्जवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यम्
योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचि मे सत्यं वचि मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवगातारम् अवधातारम् अवानोतारम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाधीतः त्वं देहत्रयाधीतः त्वं अवस्थात्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणालिं पूर्वमुच्चार्य वर्णालिं तदनन्तरम् अनुद्वारः परतरः हरेन्द्रविदम् हारेण रुद्रम् एतत्तव मनुष्यरूपम् गवायः पूर्वरूपम् अकारो मध्यमरूपम् अनुसवाश्चान्यरूपम् दिग्दुत्तररूपम् ज्ञानसन्धानम् संहिता सन्धिः सैषा गणेशविद्या निजरतकायतरी छन्दः गणपतिर्देवता ॐ गणपतये एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवङ्कुशधारिणं गदञ्चवरदं हस्ते विभराणं मोदकध्वजं रक्तं लम्बोदरं शूर्मा सरलकं रक्तवादनं रक्तगन्धानुलिप्ताभं रक्तपुष्पैर्सुमोदितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतद् अथर्वशीर्षयोधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स
स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो विवदकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षम् अशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यैनैकाममधीते तन्नमये अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति वाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूरवान् पुरैर्यजति स वै श्रवणोपमो भवति यो राजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति यः समितिभिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद भवति य एवं वेद इत्युपनिषद ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनुभिः लीयसेम देवहितं यदायुः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति श्रीमत्सद्गुरु पद्मनाभाचार्य स्वामी महाराज की जय श्रीमत्सद्गुरु ब्रह्मेशाचार्य स्वामी महाराज की जय श्री गजानन महाराज की बोलो गणपति बप्पा गणपति बप्पा गणपति बप्पा मंगलमूर्ती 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 मनापासून आभार मानतो त्यांना प्रेमपूर्वक जय सच्चिदानंद जय सच्चिदानंद। त्याचप्रमाणे मी इथे मुद्दाम नमूद करू इच्छितो आजच्या या ठिकाणी जे जमलेले सगळे हिंदू धर्मीय आहे गणेश भक्त आहे आपल्या या गणेश मंडळामध्ये जर अजून काही असे धार्मिक उपक्रम करायचे असतील तर नक्कीच आपण एकमेकांच्या सहकार्याने या ठिकाणी उत्तमोत्तम कार्यक्रम करूया आणि आजच्या या म्हापसा या भागामध्ये आपण सगळे हिंदू धर्मीय एकत्र जमले उपस्थित असलेल्या सर्व गणेश भक्तांनाही प्रेमपूर्वक जय सच्चिदानंद धन्यवाद। गणपती बाप्पा मोरया। आज सर्व हिंदू तरुण आणि श्री दत्त पद्मनाभ पीठाचे सर्व शिष्य आज इकडे जमलेले आहेत। आज संध्याकाळी 5 वाजेपर्यंत म्हापसा पोलीस स्टेशनमध्ये जो प्रबोधनात्मक कार्यक्रम झाला म्हणजे गणपती कसा पूजावा, गणपती म्हणजे काय, गणपती आम्हाला काय संदेश देतो याबद्दल उपाध्याय अनुप शेलार यांनी चांगल्या प्रमाणे पोलीस स्टेशनमध्ये प्रबोधन केलेलं आहे। त्यानंतर तिकडे अथर्व शीर्ष पठणाचा बी कार्यक्रम झालेला आहे। त्याचप्रमाणे आता हंसाबाट येथे श्री गणेश मंडळ यांच्या ठिकाणी येऊन सर्व मंडळींनी 3 वेळा गणेश अथर्व शीर्ष म्हटलेला आहे। हे गणेशोत्सव हंसाबाट
हे चांगल्या प्रकारे समाजसेवा करत आहे. म्हणजे यांचं कार्य बघितलं, याला 15 वर्ष झालेले आहे, पण या युवकांचं कार्यक्रम बघितलं ना तर सगळ्यांनी यांचं उदाहरण घ्यायचं आहे की हे समाजसेवा करत आहे. यांच्यामध्ये जो निधी येतो तो गरिबांसाठी त्यांना मदत केली जाते. अशाच प्रकारे एकामेकांना सहाय्य करून असाच गणेशोत्सव उत्सव आम्ही सर्वांनी साजरा करायचा आहे. नमस्कार. जय सच्चिदानंद. एक सार्वजनिक संस्कृती गणेश मंडळाचं नाव सांगा. माझे नाव प्रदीप रोहिदास शेटे. हांव सार्वजनिक संस्कृती गणेश मंडळाचो मंडळ ट्रस्ट त्याचे एक मेंबर जावन आसा. पयलीं हांव अध्यक्ष आसलो, पण आतां ह्या वर्सा हांव एक मेंबर म्हणून आसा. आनी ह्या वर्साचो अध्यक्ष उदय हिरवे आनी ट्रस्टाचो अध्यक्ष सुरेश रेडकर. ट्रस्टाचो अध्यक्ष सुरेश रेडकर आनी हिंदू युवा शक्तीन हांगा एक आयज येवन हांगा आमचे गणपती अंसावाट राजाचें दर्शन घेतलें आनी तेंच्यांनी आयज हांगा वचोन एक अर्थशास्त्र गणपती अर्थशास्त्र वाचलें आनी आमकां हें सगळ्यांक मातशें मनान बरेंच दिसलें. आनी अशें दिसलें की कितें तरी आयज हिंदूचें हांगा आसा आनी फुडें अशेंच जावनी तें आनी फुडें अशें जावनी की सगळे हिंदू एक जावन सगळें कितें तरी करूंक जाय, अशें जावंक जाय फुडें. आनी आमी तेंचे आभारी आहा आनी आमी तेंचे कसलेंय जर कितें आहा प्रोग्राम जाल्यार आमकां कळय, आमी तेंचे हातून हजर जातले. आनी हांव दोन श्रीमद सद्गुरु पद्मनाभ स्वामी महाराज की जय. श्रीमद